सपरिवारं सायुधं सशक्तिकं सवाहनं गंगादि सकल तीर्थदेवता सहितं अपां पतिं वरुणम् आवाहयामि ध्यायामि ओम वर्णस्मिन् कुम्भे आवाहितो प्रतिष्ठितो गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दण्डे प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं प्रवदं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शोभकर्णकं रक्तवाससं रक्तगन्धारुलेप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत् అమ్మా ఇక్కడ నుంచో ఫోటో తీస్తాట అమ్మా ఆర్యనా అమ్మంచు ఫోటో ఆర్యనా స్మైల్ 2 on 2 అరే ఎన్ని ఉన్నాయి ఎన్ని